तेन तत्रैव वसता जनस्थाननिवासिनी विरूपिता शूर्पणखा राक्षसी कामरूपिणी। ततश्शूर्पणखा वाक्यादुद्युक्तान् सर्वराक्षसान् खरं त्रिशरसं चैव दूषणं चैव राक्षसं निजघानरणे रामस्तेषां चैव पदानुगान् वने तस्मिन् निवसिता जनस्थाननिवासिनां रक्षसां निहतान्यासन् सहस्राणि 14। ततो ज्ञातिवधं श्रुत्वा रावणः क्रोधमूर्छितः सहायं वरयामास मारीचं नाम राक्षसं वार्यमाणा सुबाहो च मारीचेन स रावणः।